सर्वेभ्यो नमो नमः। अव्ययीभाव समासस्य उपरि विचारः प्रचलति। तत्र अव्ययीभावे चाकाले इति सूत्रपर्यन्तं विचारं जातम्। अद्य यथा असादृश्य इति सूत्रतः अव्ययीभावस्य उपरि विचारः भविष्यति, अव्ययीभाव समासस्य उपरि विचारः भविष्यति। तत्र अव्ययीभावे चाकाले च सूत्रानन्तरम् अत्र अद्य प्रथमं सूत्रं वर्तते। यथा असादृश्ये, यथा असादृश्ये, अत्र यथा असादृश्ये इति छेदः। अत्र यथा असादृश्ये इति पदद्वयं वर्तते। तत्र असादृश्ये इत्यस्य अर्थः वर्तते सादृश्यभिन्नार्थकः यथा शब्दः, अर्थात् सादृश्यभिन्नार्थकः सादृश्यभिन्नार्थप्रतिपादकः यथा शब्दः समर्थेन सुबन्तेन सह समस्यते। तर्हि अत्र यथा शब्दस्य अत्र यथा शब्दस्य सादृश्य भिन्नार्थे योग्यता विप्सा पदार्थान् अधिवृत्ति रूपे तो यथार्थे यथार्थत्वेनैव समासः सिद्धः वर्तते। तर्हि अस्य सूत्र तर्हि सिद्धे सति आरभ्यमाणो विधिर्नियमाय कल्पते इति धिया इदं सूत्रं नियमयति यत् सादृश्य भिन्नार्थस्यैव यथा शब्दस्य समासो भवति। अर्थात् सादृश्यार्थस्य यथा शब्दस्य समासो न भवति। तर्हि अत्र केचन अथ बालमनोरमायाम् एतदपि विचारः आगतः यत् अत्र यथा शब्दस्य यथार्थत्वेन समासः नैव सिद्धः। यथा शब्दस्य अव्ययविभक्ति इत्यादि सूत्रे विचारः वर्तते। तत्र यथा शब्दस्य पाठः वर्तते। तेन यथा शब्दस्य तत्र सूत्रे पाठ यथा शब्द उच्चारितं वर्तते, उच्चारितत्वात् तस्य समासो न भवति। अतः यथा शब्दस्य समासार्थम् इदं सूत्रं विद्यार्थकं वर्तते, नियमार्थं नास्ति। एतदपि विचारः तत्र वर्तते। तर्हि अत्र अस्य उदाहरणं वर्तते यथा हरिस्तथा हरः। अत्र यथा हरिः तथा हरः, अत्र हरेः उपमानत्वं यथा शब्दः द्योतयति। अर्थात् यथा हरिः वर्तते तथैव हर अपि वर्तते। हरि इत्यस्य अर्थः भगवान् नारायणः, हरि इत्यस्य अर्थः भगवान् महादेवः। तर्हि अत्र यथा यद् गुणवान् हरिः तथैव गुणवान् हरः अपि वर्तते इति अत्र उपमानत्वं वर्तते। तर्हि अत्र सादृश्यं वर्तते। तर्हि अत्र सादृश्यार्थ यथा शब्दः वर्तते। अत्र अतो हि तेन अत्र समासो न भवति। अत्र समासो न भवति। अथ च अत्र केचन वदन्ति यथा हरिस्तथा हरः, अत्र यथा शब्दः यथा इत्यत्र प्रकारवचने थाल् अनेन थाल् प्रत्ययो वर्तते। तर्हि थाल् प्रकारे अर्थे वर्तते, प्रकारवचने थाल् प्रत्ययो वर्तते। तर्हि अत्र अस्य अर्थः सादृश्यं कथं वर्तते तत्र उच्यते। अत्र प्रकारो नाम भेद सादृश्यम् इति। तर्हि प्रकार इत्यस्यापि अर्थः सादृश्य इति वर्तते। तस्मात् तत्र सादृश्यं वर्तते। सादृश्यार्थकः यथा शब्दः वर्तते, तेन च सह समासो तेन सह समासस्य निषेधो भवति। अतएव अग्रे विवृतौ उक्तं तेन सादृश्य इति वा यथार्थ इति वा प्राप्तं निषिध्यते। तेन सूत्रे अव्ययम् इत्यादि सूत्रे सादृश्य इत्यस्य सदृश शब्दस्य पाठः वर्तते। तेन अथ च यथार्थे यः सादृश्य आगच्छति तेन च तेन सादृश्य शब्दस्य सादृश्येन यथार्थत्वेन च प्राप्तं यत् समासः वर्तते अव्ययीभाव समासः, तस्य निषेधो भवति। अग्रे वदतु। तत्र अग्रे सूत्रं वर्तते यावदवधारणे अस्य अर्थार्थे अवधारणे अर्थे विद्यमानं यावदित्यव्ययं समर्थेन सुबन्तेन सह समस्यते सोऽव्ययीभावः।
तर्हि अत्र यावन्तः श्लोकाः तावन्तः अच्युत प्रणामा इति यावत् श्लोकम् अत्र यावन्तः श्लोकार्थे तावन्तेव अच्युत प्रणामा वर्ते तस्मात् अवधारणं वर्ते अतएव किम् अत्र अवधारणार्थे विद्यमानं यावत् इति अव्ययं वर्ते यावत् श्लोकम् इत्यत्र यावत् श्लोकसु यावत् इति यावत् श्लोक तर्हि अत्र श्लोकजस्यात् इति वर्ते तस्मात् अत्र अवधारणार्थे विद्यमानं यावत् इति अव्ययं वर्ते तस्य समर्थेन सुबन्तेन श्लोकजस् इत्यनेन साकं किं भवति समासः भवति एवञ्च यावत् से पूर्वप्रयोगः तर्हि यावत् पुनः प्रथमम् अत्र किं भवति समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुबोधातु प्रातिपदिको इत्यनेन लुक् भवति एवञ्च यतो यत्र सूत्रे प्रथमानुष्ठं किं वर्ते यावत् इति अव्ययं तद्बोध्यं लक्ष्यस्थं पदं वर्ते अत्र यावत् इति तस्य पूर्वप्रयोगः तर्हि यावत् श्लोक इति भवति एवञ्च अत्र यावत् श्लोकम् इत्यत्र सकारस्य किम् अत्र चकारः भवति षष्ठोट् इत्यनेन एवञ्च तकारस्य चकार स्तोष्णश्रुत्वे कृते सति यावत् श्लोक इति भवति सु आगच्छति तस्य अम् कृते सति यावत् श्लोकम् इति भवति पुनः उच्यते यद् अत्र यावन्तः श्लोकाः तत्र यावत् इति शब्दं वर्ते तस्मात् अत्र तु यावत् अव्ययेन साकं समासः भवति अत्र शब्दः कथं तर्हि उच्यते अत्र विग्रहे यतो यत्र नित्य समासः वर्तते तस्मात् अन्येन पदेन विग्रह अन्येन पदेन समासः वर्तते तस्मात् अन्येन पदेन विग्रह तर्हि अत्र यावत् इत्यत्र विग्रहे यत् यावत् इति यावत् शब्दः वर्तते तस्य यावन्तौ यावन्तः इति रूपः भवति एवञ्च समासे अलौकिक विग्रहे यत् यावत् इति वर्तते स अव्यय वर्तते तस्मात् अन्येन पदेन विग्रह अन्येन पदेन समासः वर्तते तस्मात् नित्य समासः वर्तते तस्मात् यावत् श्लोकमिति सिद्ध्यति अग्रे किं सूत्रमिति वदतु भो। आम् अग्रे सूत्रं वर्तते सुप्रतिना मात्रार्थे त्रिपदात्मकं सूत्रं वर्तते सुविधे प्रथमान्तं प्रतिना तृतीयान्तं मात्रार्थे सप्तम्यन्तम् अस्य अर्थः वर्तते सुबन्तं मात्रार्थे वर्तमानेन प्रतिना समर्थेन सुबन्तेन सह समस्यते सोऽव्ययी भावः अत्र पूर्वसूत्रवत् शुभामन्त्रिते पराङ्गवत्स्वरे अनेन सुप् इति प्रथमान्तस्य निवृत्तिः आगच्छति एव तर्हि पुनः सूत्रे सुप् इत्यस्य ग्रहणं किमर्थं तत्र उच्यते अत्र सुप् ग्रहणं सन्निहितस्य अव्ययस्य अननुवृत्त्यर्थं वर्तते अर्थात् पूर्वसूत्रे यत् अव्ययम् इत्यस्य निवृत्तिः आगच्छति तस्य अननुवृत्त्यर्थम् अर्थात् तस्य अनुवृत्तिः न स्यात् तदर्थम् अत्र सुप् ग्रहणं वर्तते तर्हि अत्र अर्थः अस्य भवति सुबन्तं मात्रार्थे वर्तमानेन प्रतिना समर्थेन सुबन्तेन सह वा समस्यते तर्हि साकस्य लेसः साक् प्रति लेसो मात्रा लेसः अर्थात् अत्र मात्रा इत्यस्य अर्थः लेसः तर्हि अत्र मात्रार्थे सुप्रतिना मात्रार्थे तर्हि मात्रार्थे वर्तमानं वर्तते अत्र प्रति इति यतोहि साकस्य लेसः साक् प्रति तर्हि साकगस् प्रतीति तर्हि अत्र सुबन्तं साकगस् इति मात्रार्थे वर्तमानं प्रति वर्तते अत्र साक् प्रति तत् तेन सह समस्यते तर्हि अत्र समासो भवति समासत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुब्लुक् कृते सति साक् प्रति इति भवति अथ च अत्र प्रथमान्तं पदं वर्तते सुप् इति तद्बुद्धिं लक्ष्यस्थं पदं साक् इति अतः तेनैव अत्र अतः तस्यैव अत्र पूर्णिपातः भवति तर्हि अत्र साक् इत्येव पूर्वं भवति तर्हि साक् प्रति इति भवति अथ च अत्र अदन्तव्ययीभावः नास्ति तर्हि अत्र सु आगच्छति तत्र तस्य अव्ययत्वात् अव्ययीभावस्य निलुक् भवति तर्हि साक् प्रति इति प्रयोगस्य सिद्धिः भवति अथ च अत्र अग्रेपि अत्र पङ्क्तिः वर्तते मात्रार्थे किं वृक्षं प्रति विद्युत् अत्र उच्यते मात्रार्थे इति पदं किमर्थं
तर्हि उच्यते यदि मात्रार्थे इति पदं न दीयते तर्हि अस्य अर्थः भवति सुबन्तं प्रतिना समर्थेन सुबन्तेन सह समस्यते। तर्हि वृक्षं प्रति विद्योतते विद्युत्। अत्र प्रतिशब्दस्य विप्सा अर्थः वर्तते, अत्रापि समासो भविष्यति। तर्हि अत्र द्वितीया न भविष्यति। पुनः अत्र कश्चित् वदति अत्र विप्सायां लक्षितं भूताख्यान भागविप्सासु भागविप्सासु प्रतिपर्यनवः। अनेन सूत्रेण विप्सायां प्रति इत्यस्य कर्मप्रवचनीय संज्ञा भवति। तर्हि कर्मप्रवचनीयत्वा तत्र द्वितीया विभक्तिः भवति। तर्हि यदि समासो भवति तर्हि तत्र द्वितीया विभक्तेः श्रवणं न भविष्यति। तस्मात् तद्ज्ञापकात् अत्र समासो एव न भविष्यति। तर्हि अत्र मात्रार्थ इति शब्दं किमर्थं? तर्हि उच्यते तत्र लक्षणित्थं भूताख्यान भागविप्सासु प्रतिपर्यनवः। अनेन सूत्रेण यत् कर्मप्रवचनीय संज्ञा भवति तत्तु वृक्षं प्रति सिञ्चति इत्यादौ तत्र उपसर्गात् सुनोति सुवति इत्यादि सूत्रेण यत् सत्वं भवति तस्य निषेध कृत्वा तत्र कर्मप्रवचनीय संज्ञा चरितार्थं वर्तते। कथं? यतोहि तत्र कर्मप्रवचनीय संज्ञा गति उपसर्ग संज्ञापवादः वर्तते। तर्हि गति उपसर्ग संज्ञयोः अपवादभूतम् इदं सूत्रं वर्तते। तर्हि तत्र उपसर्ग संज्ञा गति संज्ञां च बाधित्वा प्रथमं कर्मप्रवचनीय संज्ञा भवति। अथ च उपसर्गात् सुनोति इति सूत्रम् उपसर्गात् परस्य सुनोति सुवति इत्यादीनाम् अवयवस्य सकारस्य सत्वं करोति। किन्तु अत्र प्रति इति उपसर्गमेव न भविष्यति। तस्मात् तत्र सत्वं न अतः तत्र सत्वस्य बाधो भवति। अतः सत्वनिषेध कृत्वा कर्मप्रवचनीय संज्ञा चरितार्थं वर्तते। अतः अत्र सूत्रे मात्रार्थे इति पदम् अवश्यमेव दातव्यम्। तेन वृक्षं प्रति विद्योतते विद्युत्। अत्र समासो न भवति यतोहि अत्र प्रतिशब्दः विप्सायां वर्तते, न तु मात्रार्थे इति। अग्रे वदतु भो। अग्रे सूत्रं वर्तते अक्षशलाका संख्या परिणाम। तत्र द्विपदात्मकं इदं सूत्रम्। अक्षशलाका संख्या इति समस्त प्रथमान्तं वर्तेन च परिणा इति तृतीयान्तं वर्तते। तत्र अक्षशलाका संख्या इत्यस्य विग्रहार्थे अक्षश्च शलाकाश्च संख्या च इति अक्षशलाका संख्या। अत्र इतरेतरि योगद्वन्द्वसमासः वर्तते। एवं तर्हि अत्र अक्षशलाका संख्या सूत्रस्य अर्थः वर्तते अक्षशलाका इत्येतदनन्तरं शब्द प्रातिपदिका समर्थ सुबन्तात् परिणासः समस्यते समर्थ सुबन्तं परिणासः समस्यते स्वव्ययी भावः। एवं च संख्यावाचक प्रातिपदिकं संख्या समर्थं सुबन्तं परिणासः समस्यते स्वव्ययी भावः इति अर्थः वर्तते। तत्र अक्षरेण विपरीतं वृत्तम् अक्षपय। अत्र एकं वार्तिकं वर्तते द्यूत व्यवहारे पराजय एव अयं समासः। अर्थात् द्यूत पंचभिः अक्षि शलाकैर्भिः वा वर्तते क्रीडा तस्य द्यूतम् इति उच्यते। द्यूतं तावत् पञ्चभिः अक्षैः शलाकाभिर्वा भवति। द्यूतं तावत् पञ्चभिः अक्षैः शलाकाभिर्वा भवति। तर्हि यत्र द्यूत पराजय भवति तत्रैव द्यूतं किं भवति? द्यूतं प्रायः पञ्चभिः अक्षैः शलाकाभिर्वा भवति। यदि अक्षः शलाका कृत्स्ना उत्तना आवञ्चो वा पतन्ति, अर्थात् तत्र या पञ्च शलाकाः सन्ति ते उत्कृष्टाः अथवा आवञ्च अर्थात् ते पञ्चैः अपि उपरि भवन्ति अथवा अधः भवन्ति, तदा पातयिता जयति। अर्थात् यः पासां पातयति सः जयति। किन्तु तत्र यदि एकोऽपि शलाका विपरीता भवति अन्यतः तर्हि पातयितायाः पराजयो भवति। तर्हि तत्र यत्र पराजय अर्थस्य प्रतीतिः भवति तत्रैव इदं सूत्रं समासः करोति। वदतु पुनः एकवारं वदतु यत् इदं द्यूतं तावत् पञ्चभिः अक्षैः शलाकाभिर्वा भवति। अग्रे यदि अक्षाः शलाकाः कृत्स्ना उत्तना आवञ्चो वा पतन्ति तदा पातयिता जयति, विपरीते च पराजयो भवति। तस्मात् अत्र पञ्चभिः अक्षैः इदं द्यूतं तावत् पञ्चभिः अक्षैः शलाकाभिर्वा भवति इति द्यूतं वर्तते। तत्र
यत् सलाकार्थे अक्षय वर्ते स इति आवञ्चः भवति उक्त्वा पञ्चै अपि पञ्चापि शलाका उत्तनाः भवन्ति अर्थात् उपरि भवन्ति अथवा अधः भवन्ति। तत् पञ्चापि शलाका उत्तना भवति उक्त्वा अधः भवति आवञ्चः भवति तदा यत् पातयिता इत्यस्य किं भवति पातयितायाः जयो भवति एवञ्च यदा किं भवति तत्र एकोऽपि विपरीतं भवति तर्हि किं भवति पातयितायाः पराजयो भवति तत्र उदाहरणं वर्तते अत्र किम् अक्षेण विपरीतं वृत्तम् अक्षपरि तर्हि अत्र अक्षेण विपरीतं वर्तते तस्मात् अत्र किं वर्तते न तु अत्र पञ्चैः शलाका अत्र किं शलाकाभिः तत्र नापि आवञ्चः वर्तते एवञ्च नापि उत्तना वर्तते तस्मात् अत्र किम् अत्र यत् एक अक्षशलाका सा किं विपरीतं वर्तते यतो यदि अत्र तत्र चतुरः शलाका वर्तते तत्र चतुरः शलाका किं भवति यदि आवञ्चः भवति तर्हि यत् एकशलाका सा किं भवति एक शलाका सा उत्तना भवति एवञ्च यदि चत्वारि भवन्ति तर्हि यः शेषः एकः सा आवञ्चः वदति तस्मात् किम् अक्षेण विपरीतं वर्तते तस्मात् किं पराजय वर्तते अतः द्यूतव्यवहारे पराजय वर्तते तस्मात् समासः वर्तते तर्हि अक्षपरि भवति एवमेव शलाकापरि तत्र शलाकया विपरीतं वृत्तं शलाकापरि एवम् एकेन विपरीतं वृत्तम् एकपरि इत्यत्रापि किम् एकेन अक्षेण किं भवति अत्र विपरीतं वर्तते तस्मात् अत्र किं पराजयः वर्तते तस्मात् किम् एकपरि शलाकापरि अक्षपरि इत्यादि समासः भवति अग्रे किं सूत्रमिति वदतु अग्रे सूत्रं वर्तते विभाषा अस्य अधिकारः गच्छति उत्तरसूत्रस्य अधिकारो गच्छति विभाषा अधिकारम् एतत् सामर्थ्यादेव प्राचीनानां नित्यसमासत्वम् एतत् सामर्थ्यादेव अर्थात् मध्यपाद सामर्थ्यादेव पूर्वसूत्राणां नित्यसमासत्वं भवति किन्तु सुप्सुपा इति तु न किन्तु अग्रेपि उक्तं सुप्सुपा इति तु न नित्यसमासः अभ्याम् इत्यादि समासविधानात् ज्ञापकात् तर्हि अस्य कः अस्य इति उच्यते अत्र यदि सुप्सुपा इति समासः नित्यः भवति तर्हि तत्र विश्वस्य पटुः विश्वस्पटुः अथ च पूर्वं भूतो भूतपरः इत्यादौ यत् विग्रहो वर्तते तद् तस्य अर्थात् इत्यनयोः तत्र विश्वस्पटुः इत्यस्य विश्वस्य पटुः विश्वस्पटुः अथ च पूर्वं भूतो भूतपूर्वः इत्यादीनां यत् भाष्ये विग्रहो वर्तते तन्न स्यात् यतोहि अस्वपद अविग्रहो वा नित्यसमासः भवति तर्हि यदि नित्यसमासः स्यात् तर्हि अत्र विग्रहो न स्यात् किन्तु अत्र भाष्यकारेण स्वपद विग्रहं कृतं वर्तते तस्मात् ज्ञायते अत्र सुप्सुपा इति नित्यसमासः नास्ति अथ च अत्र यदि सुप्सुपा इति समासः नित्यः भवति तर्हि यतोहि प्राक्-अजारात् समासः इत्यत्र प्राक् ग्रहणम् एक संज्ञाधिकारे संज्ञाद्वय समावेशार्थं वर्तते तदा व्यर्थं भविष्यति यतोहि अत्र सुप्सुपानेन समासो भवति अथ च अव्ययम् इत्यादिना तस्य समासस्य अव्ययीभाव संज्ञा भविष्यति तस्मात् तत्र प्राक् ग्रहणं व्यर्थमेव भवति तर्हि अथ च अव्ययीभावादि अव्ययम् इत्यादिना यत् अव्ययीभाव समासः क्रियते तदव्यर्थं भवति यतोहि तत्र सुप्सुपा समासस्य कृते तस्य अव्ययीभावादि संज्ञा क्रियते तथापि प्रयोगाणां सिद्धिः भविष्यति एव तर्हि तत्र तेषाम् अव्ययीभावादि समासं कृत्वा तत्र संज्ञाकरणं व्यर्थं भवति तत्र समासं व्यर्थम् अतः तदेव अव्ययीभावादि समासविधानमेव ज्ञापकं वर्तते यत् सुप्सुपा इति समासः नित्यसमासः नास्ति। आम् अग्रे सूत्रं वर्तते अपरिबहिरञ्च वा पञ्चम्या तत्र सूत्रं वर्तते अपरिबहिरञ्च वा पञ्चम्या अत्र अपरिबहिरञ्च वा इति प्रथमान्तं वर्तते समस्तप्रथमान्तं पञ्चम्या इति किं वर्तते तृतीयान्तं वर्तते तत्र अपरिबहिरञ्च वा इत्यस्य विग्रहः वर्तते
अप च बहि च आणि अप च परि च बहि बहि च अंच बहिश्च तत्र अभ्यं वर्तते बहिस्थिति अभ्यं वर्तते आं च बहिश्च इति एवञ्च अंचु च इति अपरि बहिरञ्चवः अत्र समासार्थे अंच पंचमः तृतीयान्तं वर्तते तत्र अस्य सूत्रस्य अर्थः वर्तते अप परि बहि इत्येतन्निमित्तम् अव्ययम् पञ्चम्यन्तेन समर्थेन सुबन्तेन सह समस्यते सह वा समस्यते सोऽव्ययी भावः यतो हि महाविभाषाधिकारः अपि अत्र आगच्छति पूर्वसूत्रेण विभाषायत् सूत्रेण एवञ्च अंचुक प्रकृतिकं सुबन्तं पञ्चम्यन्तेन समर्थेन सुबन्तेन सह समस्यते सोऽव्ययी सह वा समस्यते सोऽव्ययी भावः इति तर्हि अत्र अपविष्णुसंसारः अपविष्णु इत्यत्र अपविष्णोः इति किं वर्तते विष्णु अत्र लौकिक विग्रहं वर्तते तत्र विष्णु विष्णु तत्र विष्णु गसि अप इति वर्तते तर्हि अत्र अप इति अव्ययं वर्तते तस्य पञ्चम्यन्तेन विष्णु गसि इत्यनेन साकं किं भवति समर्थेन सुबन्तेन साकं समासः भवति एवञ्च समासः तत्संज्ञा प्रातिपदिकत्वात् सुपोधात् प्रातिपदिक इत्यनेन लुग् भवति सुपोधात् प्रातिपदिकयोः इत्यनेन एवञ्च अत्र अप इत्यस्य पूर्वप्रयोगः भवति यत्र पञ्च प्रथमान्तं वर्तते अपरिबहिरञ्च वा तत्र अप इत्यनेन अप इत्यस्य किं भवति तो यत्र प्रथमान्तेन यतो अप इत्यस्य वर्तते तस्मात् अप इत्यस्य तद्बुद्धिं लक्ष्य सम्पदं वर्तते अप इति तस्य किं भवति पूर्वप्रयोगः भवति अप विष्णु इति भवति एवञ्च सु आगच्छति तस्य लुक् कृते सति अव्यभाष्यतेन तर्हि अप विष्णु इति भवति एवञ्च महाविभाषाधिकारः आगच्छति तस्मात् विकल्पेन भवति यदा न भवति तदा अप विष्णु इति वाक्यमेव भवति एवञ्च एवमेव अप परिविष्णु इत्यत्रापि विष्णु गसि परि इति वर्तते तत्रापि समासत्वात् संज्ञा प्रातिपदिकत्वात् लोक अपि परि इत्यस्य पूर्वप्रयोगः एवञ्च किं भवति सु तस्य लुक् कृते सति परिविष्णु एवञ्च यदा न भवति परिविष्णु एवञ्च बहिर्वना इत्यत्र बहिः इति वर्तते तत्र किं बहि वन गसि बहिषिति वर्तते अत्रापि अंच सकार इत्यस्य ऋकारः भवति अंच तर्हि बहिर्वनम् इति भवति यतो यत्र सूतस्य अं भवति न विभावः त्वं तु पञ्चम्याते एवञ्च प्राग्वनं प्राग्वनात् इति अंचु इत्यस्य उदाहरणं वर्तते अंचु प्रकृतिं सुबन्तं वर्तते यतो यत्र प्राञ्च इति प्राञ्चु गसीति तस्य अपि ते तस्मात् अत्र प्राञ्चु शब्दः वर्तते न प्रपूर्वक अंचु धातु वर्तते न प्राच्सु इति एवञ्च वनगसि प्राच्सु इति वर्तते प्राच्सु इत्यस्य पूर्वप्रयोगः भवति समासत्वात् संज्ञा प्रातिपदिकत्वात् सुपोधात् प्रातिपदिकत्वेन लुक् एवञ्च पूर्वप्रयोगः प्राच् इत्यस्य एवञ्च चकारस्य कुहोषितेन कुत्ते कृते सति गकारः एवञ्च प्राग् वन इति वर्तते सुआगतस्य अं कृते सति प्राग्वनम् इति भवति यदा विकल्पेन महाविभाषाधिकारः आगच्छति यदा न भवति प्राग्वनात् इति भवति अग्रे किं सूत्रमिति वदतु भोः आम् अग्रे सूत्रं वर्तते आङ् मर्यादा विद्यो अस्य अर्थः वर्तते आङ् मर्यादा विद्यो अस्य अर्थः वर्तते मर्यादा अविद्यर्थकः या आङ् तत्प्रकृतिकं सुबन्तं पञ्चम्यन्त प्रकृतिकेन समर्थ सुबन्तेन सह वा समस्यते सोऽव्ययी भावः अत्र मर्यादा अविधि इति पदद्वयं वर्तते तयोः कः अर्थः इति चेदुच्यते तेन विना मर्यादा तत्सहितो अभिविधिः तर्हि इत्यभौ अर्थौ विद्यमानः यः आङ् तत्प्रकृतिकं सुबन्तं समर्थेन पञ्चम्यन्त प्रकृतिकेन सुबन्तेन समस्यते सोऽव्ययी भावः सह वा समस्यते सोऽव्ययी भावः इति अर्थः भवति एव तस्य अत्र अभिविधेः मर्यादायाः उदाहरणं वर्तते अभ्यग्निसल्भाः पतन्ति तर्हि तत्र एकवारम् आम् अस्य उदाहरणं वर्तते आमुक्तिः संसारः अर्थात् मुक्तेः प्राक् संसारः वर्तते अर्थात् मुक्तिं तेन विना मर्यादा तर्हि मुक्तिं विना संसारः वर्तते अर्थात् यावत् संसारः वर्तते तावत् मुक्तिः नास्ति अस्य मुक्तेः पश्चात् संसारं न भवति तर्हि तेन विना अर्थात्
मुक्तिं विना संसारः वर्तते, अर्थात् संसारे सर्वमस्ति किन्तु मुक्तिः नास्ति। अथ च मुक्तौ पुनः संसारं न भवति। अतः तेन विना अर्थात् मुक्तिं विना अत्र संसारः वर्तते। यत्र मर्यादा अर्थस्य प्रतीतिः वर्तते, तस्मात् अत्र समासो भवति। तर्हि अत्र मर्यादार्थकः या मर्यादार्थकः आङ् वर्तते, आमुक्तिः संसार अत्र मुक्तिगस आ इति वर्तते। तर्हि अत्र मर्यादार्थकः आङ् वर्तते आ इति तस्य समर्थेन पंचम्यन्त प्रकृतिकेन सुबन्तेन मुक्तिगसि इत्यनेन समासो भवति। तस्मात् अत्र समासत्वात् प्रातिपदिक संज्ञा भवति। प्रातिपदिकत्वात् सुबलु क्रियते सति। अथ च अत्र आङ् इति प्रथमान्तं पदं वर्तते। समासशास्त्रे आङ् मर्यादा अभिविद्यो इत्यस्मिन् शास्त्रे प्रथमान्तं पदम् आङ् इति वर्तते। तद्बोध्यं लक्ष्यस्थं पदम् आ इति तस्य पूर्वप्रयोगे भवति। तर्हि आ मुक्ति इति भवति। अथ च सु आगच्छति, तस्य सु आगच्छति, तस्य लुक् भवति। तर्हि आमुक्ति संसारः इति भवति। अथ च यदा विभाषाधिकारः वर्तते एव, तर्हि यदा समासो एक विभाषया यदा समासो न भवति तदा आमुक्ते इति प्रयोग इति लौकिक प्रयोगमेव भवति। तथैव आबालं हरिभक्तिः, आबालं हरिभक्तिः अत्र अविविधे अर्थस्य प्रतीतिः वर्तते। यतो यत्र अविविधिः नाम तत्सहितो अविविधिः। तर्हि अत्र बालसहितो हरिभक्तिः वर्तते। अर्थात् या बाला वर्तते तम हरिभक्तिः वर्तते। अतः अत्र बालसहितो हरिभक्तिः वर्तते। तर्हि बालभ्यस् आ इत्यत्र समासो भवति। अथ च समासतः प्रातिपदिक संज्ञा सुबलु कृते सति आ इत्यस्य पूर्वप्रयोगे आबाल इति भवति। बाल इति अदन्त वर्तते। तर्हि अदन्ता नाभि भावदत्वं पंचम्या अनेन अत्र समासत्व अत्र सुप लुक् यद् भवति अव्ययी भावश्चनेन तस्य निषेधो भवति। अथ तर्हि अत्र शुभ लुक् न भवति, अपि तस्य स्थाने अम् आदेशः भवति। तर्हि आ बाल अम् इति भवति। तर्हि वर्णसम्मेलने अम् पुनः पूर्वरूपे आ बालम् इति भवति। तर्हि आ बालं हरिभक्तिः प्रयोगस्य सिद्धिः भवति। अथ च विभाषया एकदा समासो न भवति तदा आ बालेभ्यः इति वाक्यमेव जायते। तर्हि अग्रे सूत्रं वर्तते लक्षणे नाभिप्रति आभिमुख्ये। अत्र आभिमुख्य द्योतको अभिप्रति चिन्हवाचिना सह समस्यते इति चिन्हवाचिना सह प्रागवत् इति वृत्ति वर्तते। तर्हि अत्र लक्षणेनिति तृतीयान्तं वर्तते, आभिप्रति इति समस्त द्वितीयान्तं वर्तते, एवञ्च आभिमुख्ये इति किं वर्तते, सप्तम्यन्तं वर्तते। क्षम्यताम्, अत्र त्रुटि जातः। आभिप्रति इति प्रथमान्तं वर्तते, द्वितीयान्तं नास्ति। प्रथमाया द्विवचनान्तं आभिप्रति इति। तर्हि अत्र अस्य अर्थः भवति अभिप्रति इति, अभि च प्रति च इति अभिप्रति इति वर्तते। पुनः तर्हि उच्यते अत्र अस्य सूत्रस्य अर्थः भवति अभिमुख्य द्योतकौ मतलब आभिमुख्य द्योतकौ अभिप्रति इत्येतदन्यतरौ अव्यये लक्षणेन समर्थेन सुबन्तेन सह वा समस्यते सो वे भावः इति। तर्हि अत्र अभ्यग्निशलभः पतन्ति इत्यत्र अग्निमभि इति लौकिक विग्रह वाक्यं वर्तते। तर्हि अत्र अग्नि अम् अभि इति वर्तते। तर्हि अत्र किं वर्तते, आभिमुख्य द्योतक अत्र अभि इति वर्तते। तस्य लक्षणेन किं अग्नित्यने यत् अभि वर्तते तस्य अग्नित्यने लक्षणेन साकं किं भवति, समासः भवति। तर्हि अत्र एवञ्च समासतः सुपदातात् लुक् भवति, एवञ्च पूर्वप्रयोगे कृते सति अभि अग्नि इति भवति, यण् कृते सति अभ्यग्नि इति भवति।
तर्हि अत्र अभ्यग्निति भवति एवञ्च अभि अग्निति भवति तत्र यण् से अभ्यग्निति भवति एवञ्च महाव्यासादिकाय भवति यदा नमोत्तरी अग्निमभिति वर्तते एवञ्च प्रत्यग्नि अग्निं प्रति इत्यस्य अर्थः क्या? आम् अभ्यग्नि इत्यस्य इत्यस्मात् बोधो। अभ्यग्निशलभः पतन्ति। तत्र अहं वदामि, तत्र अग्निज्ञापकं शलभकर्तृकम् अग्न्यभिमुखं पतनम्, अर्थात् अग्निनिष्ठा या ज्ञापकता तादृश ज्ञापकता निरूपिता या पतन्निष्ठ या शलभकर्तृकं पतन्निष्ठा शलभकर्तृक पतन्निष्ठा ज्ञाप्यता तादृश तादृश ज्ञाप्यता निरूपित अभ्यग्नि अग्नि अभिमुखं पतनम् इति। किं तत्र अग्निनिष्ठाया ज्ञापक तत्र अग्निनिष्ठा ज्ञापकता वर्तते। तर्हि अग्निनिष्ठाया ज्ञापकता शलभनिष्ठाया ज्ञाप्यता शलभ तादृश ज्ञापकता निरूपिता या शलभनिष्ठा ज्ञाप्यता शलभकर्तृक पतन्निष्ठा ज्ञाप्यता। शलभकर्तृक पतनं वर्तते। अग्निनिष्ठाया ज्ञापकता तादृश ज्ञापकता निरूपिता कर्तृक पतन्निष्ठाया ज्ञाप्यता तादृश ज्ञाप्यतावत् तादृश ज्ञाप्यतावत् एव वर्तते अग्न्यभिमुखं पतनम्। शलभ क्षुद्रजन्तवः अर्थात् कीट मक्षिका इत्यादि ते अग्न्यभिमुखं पतन्ति, तर्हि तेषाम् अग्न्यभिमुखं पतनं किं वर्तते? ज्ञाप्यतावत् वर्तते। अर्थात् शलभकर्तृक पतन्निष्ठा ज्ञाप्यता वर्तते अग्न्यभिमुखं पतनम्। तर्हि अत्र अग्निनिष्ठाया ज्ञापकता तस्मात् तत्र अग्निनिष्ठाया ज्ञापकता तादृश ज्ञापकता निरूपिता शलभकर्तृक पतन्निष्ठाया ज्ञापकता तादृश ज्ञाप्यतावत् अग्न्यभिमुखं पतनम्। तादृश ज्ञाप्यतावत् अग्न्यभिमुखं पतनम् इति अत्र अर्थः भवति। एवञ्च एवमेव अग्निं प्रत्यग्नि अग्निं प्रति तत्रापि अग्रे किं सूत्रमिति वदतु भोः। अग्रे सूत्रं वर्तते अनुर्यत् समया अस्य वृत्तिः वर्तते यं पदार्थं समयाद्योच्यते तेन लक्षणभूतेन अनुः समस्यते। अर्थात् अनुः आम् तर्हि अत्र अस्य अर्थः अनुर्यत् समय अस्य अर्थः भवति अस्य वृत्तिः वर्तते यं पदार्थं समयाद्युच्यते तेन लक्षणभूतेन अनुः समस्यते सोऽव्ययः भवति। तर्हि अत्र अस्य अर्थो भवति यस्य सामीप्यं समयाद्युच्यते तेन वस्तु सत् लक्षणभूतेन अनुः समस्यते सोऽव्ययी भावः विभासया। अत्र अव्ययम् इत्यादिना एव सामीप्य अर्थे विद्यमानस्य समासो सिद्धः सूत्रं विभासार्थं वर्तते। यतोहि अव्ययम् इति सूत्रं नित्यं समासः करोति, तर्हि विभासार्थम् इदं सूत्रं वर्तते इति। अत्र लक्षण शब्दः वस्तु सत् निमित्तपरः वर्तते, अतः तस्य ज्ञातत्वेन अन्वयो न भवति, अपि तु अथ च तेनैव कारणात् तस्य शाब्दबोधे लक्ष्यलक्षणभावस्य प्रतीतिः अपि न भवति। तस्मात् अत्र वनस्य समीपम् इति लौकिक विग्रहो करणीयः, न तु वनं समीपम्। अथ च यदि तस्य कर्म प्रवचनीय संज्ञा स्वीक्रियते तदा तु वनम् अनु इति वनं समीपे इति विग्रहो कर्तुं शक्यते, किन्तु अलौकिक विग्रह तु वन अम् अनु इत्येव भवति। तर्हि अत्र यस्य सामीप्यं समय अर्थात् तर्हि अत्र वन अम् अनु इति भवति। अथ च अत्र अनुवनम् असनिर्गतः अस्य अर्थः वर्तते वनस्य समीपं गत इत्यर्थः। अर्थात् वनस्य समीपम् असनिः गतः, असनिः इत्यस्य अर्थः वज्रमिति। तर्हि वनस्य समीपं वज्रम् अपतत्, अर्थात् वनस्य समीपं वज्रम् अगमत्, तर्हि वनस्य समीपं वज्रं गतः इत्यर्थे अत्र समासो भवति। तर्हि वन अम् अनु अत्र यस्य सामीप्यं समयाद्योच्यते अत्र वनस्य सामीप्यं समयाद्योच्यते, अतः तेन वस्तु सद्लक्षणभूतेन वन अम् इत्यनेन अनुः समस्यते।
तस्मात् तत्र समासो भवति। समासत्वात् प्रातिपदिक संज्ञा, प्रातिपदिकत्वात् सुबुलुक तत्र प्रथमान्त पदम समासदायक शास्त्रे प्रथमान्त पदम अनु इति तस्य उपप्रयोगो भवति। तर्हि अनुवनम् इति भवति। तर्हि अनुवनम् अस्नेर्गतः इत्यस्य प्रयोगस्य सिद्धिः भवति। तर्हि अनुवनम् अस्नेर्गतः इति प्रयोगो साधुतां याति। अत्र अस्य अर्थः वनस्य समीपं गत इत्यर्थः इति। अग्रे तत्र अग्रे सूत्रं वर्तते यस्य चायामः, यस्य इति षष्ठ्यन्तं, च इति अव्ययपदम्, आयामः इति प्रथमान्तं। तत्र आयामो दैर्घ्यमिति। तर्हि अत्र वृत्तिः वर्तते यं पदार्थं समयाद्युच्यते तेन लक्षणभूतेन अनुसमस्यते। आम्, समयः नास्ति भो अत्र, अनुना यं पदार्थं समयाद्युच्यते तेन लक्षणभूतेन अनुसमस्यते इति वृत्तिः वर्तते तत्र। एवञ्च तत्र यस्य दैर्घ्यम् अनुनाद्योच्यते भो, यं पदार्थं समयाद्युच्यते इति तु एनर्य समयः अस्य वृत्तिः। तत् त्रुटिः जाता। तत्र यस्य दैर्घ्यम् अनुनाद्योच्यते तेन लक्षणभूतेन अनुसमस्यते। तत्र यस्य दैर्घ्यम् इत्यस्य अर्थः वर्तते यत् दैर्घ्य सदृश दैर्घ्यम् इति। तस्मात् अर्थः अस्ति यत् दैर्घ्य सदृश दैर्घ्यम् अनुनाद्योच्यते तेन लक्षणभूतेन समर्थ सुबन्तेन साकम् अनुसमस्यते सोऽव्ययीभावः इति। तत्र अनुगंगम वाराणसी। अत्र गंगा अनुगंगम वाराणसी तत्र गंगाया अनु इति वर्तते। तत्र गंगा गस अनु इति वर्तते। तस्मात् अत्र यस्य दैर्घ्यं तर्हि यद् दैर्घ्य सदृश दैर्घ्यम् अनुनाद्यते। तस्मात् अत्र गंगा दैर्घ्य सदृश दैर्घ्यम् अनुनाद्यते। यतो यत्र तस्मात् यद् दैर्घ्य सदृश दैर्घ्यम् अनुनाद्यते गंगा दैर्घ्य सदृश दैर्घ्यम् अनुनाद्यते। तर्हि तेन लक्षणभूतेन समर्थेन सुबन्तेन गंगा का सतेन साकम् अनुसमस्यते। तस्मात् पुनः अत्र किं भवति, गंगा पूर्वप्रयोगः भवति, समासत्वात् प्रातिसंज्ञा प्रातिपदिकत्वात् सुपो धातु प्रातिपदिकयोः लुक्। एवञ्च गंगायाः पूर्वप्रयोगः भवति। एवञ्च किं भवति अत्र अनु इत्यस्य पूर्वप्रयोगः, तत् त्रुटिः जाता। अनु इत्यस्य पूर्वप्रयोगः भवति, तत् अनु गंगा इति भवति। एवञ्च पुनः अत्र एक विभक्ति च पूर्वनिपाते तत्र विभक्ते यत् नियत विभक्तिकम् तत्र गंगा इत्यस्य किं भवति, उपसर्जन संज्ञा भवति। एवञ्च उपसर्जनात् गोस्त्रोः उपसर्जनस्य इत्यनेन भवति। ऋस्वनपुंसके प्रातिपदिकस्य इत्यनेन नपुंसकत्वात् नास्ति, तत्र त्रुटिः जाता। अत्र ऋस्वनपुंसके प्रातिपदिकस्य इत्यनेन नपुंसकत्वात् इति। अत्र एक विभक्ति नास्ति न, गंगाया अनु इति। आम्, तर्हि अत्र ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वः भवति। तर्हि अनुगङ् इति भवति। स्वादित्य तस्य अम् कृते सति अनुगङ्गम् इति भवति। अनुगंगम वाराणसी अर्थात गंगा दैर्घ्य सदृश दैर्घ्यं वर्तते वाराणस्य। तस्मात् वाराणसी गंगा दैर्घ्य सदृश दैर्घ्यः वर्तते। एवमेव तत्र वरञ्च तदनश्चेति वरानः तस्यादूरे भवानगरी इति वाराणसी। अत्र अदूर भविष्यति अण् कृते सति। एवञ्च टिड्ढाणाद इत्यनेन गीप् कृते सति वाराणसी इत्यस्य सिद्धिः भवति। अग्रे किं सूत्रमिति वदतु भो। अग्रे सूत्रं वर्तते तिष्ठद्गो प्रभृतीनि च। अग्रे सूत्रं वर्तते तिष्ठद्गो प्रभृतीनि च। अत्र वृत्तेः एतानि निपात्यन्ते, अर्थात् तिष्ठद्गो प्रभृतीनि शब्दानि निपात्यन्ते। तत्र तिष्ठद्गो अत्र सर्वप्रथमं तिष्ठन्ति इति स्त्रीलिङ्गशब्दस्य पुंवत्वं निपात्यते। तर्हि तिष्ठद् इति भवति। अथ च तस्य पूर्वनिपातमपि पूर्वप्रयोगमपि निपात्यते। अथ च अत्र तस्य गो इत्यनेन साकं समासम् अपि निपातनात् भवति। तिष्ठद् गो इति भवति। गो इत्यस्य उपसर्जनत्वात् गो इति उपसर्जनं भवति। अथ च तस्य गोस्त्रीयोरुपसर्जनस्य ह्रस्वे सति तिष्ठद् गो इति प्रयोगो सिद्धिः भवति। तर्हि अत्र तिष्ठद् गो शब्दस्य निपातनम् एवं प्रकारेण भवति। अस्य अर्थात् तिष्ठन्ति गावो यस्मिन् काले स तिष्ठद् गो दोहन कालः। अर्थात् यस्मिन् काले गावः तिष्ठन्ति स्थिराः भवन्ति स कालः तिष्ठद् गो कालः दोहन कालः इत्यवत्। अर्थात् तस्य अर्थः दोहन काले, यतो हि दोहन काले गावः स्थिराः भवन्ति, स्थिर रूपेण तत्र तिष्ठन्ति, स्थिराः तिष्ठन्ति, तेन ग्वालाः तेषां दुग्धं दुहन्ति, सारल्येन दुहन्ति। तस्मात् तत्र
तस्मिन् काले गावः तिष्ठन्ति अर्थात् स्थिराः भवन्ति। अतः दोहनकालः तिष्ठद्गुकालः इति कथ्यते। अथ च आयति गवम् अत्रापि सत्रादेशः अथ च स्त्रिया पुंवदनेन यद् पुंवत्वं प्राप्तं तस्य अभावः। अथ च समासान्त तच् प्रत्ययस्य किं भवति अत्र निपातनं भवति तर्हि आयति गवम् इत्यस्य भवति। अस्य अर्थः आयन्ति गावो यस्मिन् काले सा आयति गवम् इति। अग्रे ये सत्रादेशः पुंवद्भाविनः समासः। ये सत्रादेशः आयति गवम् अत्र सत्रादेशः पुंवद्भाविनः समासान्तस्य निपात्यते। तस्मात् अत्र पुंवद्भाविनः केन स्त्रिया पुंवदनेन सम्पूर्णं स्त्रियाः पुंवद्भासित पुष्कादनुं स्त्रिया पुंवद्भासित पुष्कादनुं समानाधिकरणस्य